नित्य हृदय स्त्रोत अगस्त्य ऋषिरनुष्टुप् छन्द आदित्य हृदयभूतो भगवान् ब्रह्मदेवता निरस्तशेष विघ्नतया ब्रह्मा विद्या सिद्धौ सर्वत्र जय सिद्धो च विनियोग दिशादिन्यास। ॐ अगस्त्य ऋषये नमः। शिरसि अनुष्टुप्छन्दसे नमः। मुखे आदित्य हृदय भूत ब्रह्मदेवताय नमः। यदि ॐ बीजाय नमः। गुहो रश्मिमते शक्तये नमः। पादयो ॐ तत्सवितुर्त्यागी गायत्री कीलकाय नमः। नभो करन्यास। ॐ रश्मिमते अङ्गुष्ठभ्यां नमः। ॐ समुद्यते तर्जनीभ्यां नमः। ॐ देवासुरनमस्कृताय मध्यभामाय नमः। ॐ विवसते अनामिकाभ्यां नमः। ॐ भास्कराय कनिष्ठकाभ्यां नमः। ॐ भुवनेश्वराय करतल करपृष्ठभां नमः। हृदयादि अग्न्यास। ॐ रश्मिमते हृदयाय नमः। ॐ समुद्यते शिरसे स्वाहा। ॐ देवासुरनमस्कृताय शिखाय वसिष्ठ। ॐ विवसते कवचाय हूं। ॐ भास्कराय नेत्राय वसिष्ठ। ॐ भुवनेश्वराय अस्त्राय फट्। इस प्रकार न्यास करके निम्नांकित मंत्रों से भगवान सूर्य का ध्यान एवं नमस्कार करना चाहिए। ॐ भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितिं रावणं चाग्रतो दुष्टवा युद्धाय समुपस्थितिं देवतस्रः समागम्य द्रष्टुं भाग्यतो रणम उपागम्य ब्रवीद रामम् अगस्त्यो भगवानस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरेण वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं जयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रश्नमायुर्वर्धनमुत्तमं रश्मिमन्तं समुन्दन्तं देवासुरनमस्कृतं पूज्यस्य विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मता को तेजस्वी रश्मि भवन एष देवासुरगणान् लोकान् पाति गवैस्तिभिः। एष ब्रह्मा च विष्णु च शिवस्कन्द प्रजापति महेन्द्रो धनद कालो यम सोमो ह्याम्पपति पितरो वसौ वसाद्या अश्विनो मारुतो मनु वायुर्वहेन प्रजा प्राणा ऋतुकर्ता प्रभाकर। आदित्य सविता सूर्य खगपूषा गभैस्तिमान सुवर्ण सदुस्रो भानु हिरण्यरता दिवाकर हरिद्रौसो सहस्रार्चि सप्तसप्ति मरीचिमान तिम्योर्नमथन शम्भुसुतष्टा मार्तण्डको अश्वमान हिरण्यगर्भा शिशिरस्तपनो अहस्करो रवि अग्निगर्भो अदिते पुत्र शङ्खशिशिरनाशन। व्यामनो नातस्तमो भेदी मृगयुजी समापरग धनवृष्टिरपामा मित्रो विन्धवीथि प्लवङ्गमा अतापि मण्डली मृत्यु पिङ्गल सर्वतापना कविविस्रुवा महातेजा रक्त सर्वभावोदभव नक्षत्रग्रहतारणामदीपो विश्वभवन तेजसमापि तेजस्वी द्वादशमतन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायात्रये नमः। ज्योतिर्गणनामपतये दिनाधिपतये नमः। जयाय जयभद्राय हर्षस्रवाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मोसानाय च्युतसाय सुरायादित्यवर्चसे भस्वते सर्ववक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नयामिताप्तने कृतज्ञाय देवाय ज्योतिषामपतये नमः। तप्तचामीकराभाय हरय विश्वकर्मणे नमस्तो अभिनिधानाय रुचय लोकसाक्षिणे। नासत्यस्य वैभूतं तमेष सुजति प्रभु पायत्यस तपत्यस वर्षत्यस गभस्थिति। एष सुप्तेषु जागृति भूतेषु परिनिष्ठिता। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम। देवास्रच कृतौ वैस्रच कृतान्नाम फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभु। एनमपात्तसु क्रेच्छसु कान्तरेषु भयेषु च कीर्तयन् पुरुषः क्षत्रियनवसीदति राघव। पूजस्वेन्नमेकाग्रो देवदेवं जगत्पतितं। त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। असिमञ्छणो महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो अगस्त्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको अभवतो तदा। धारयामास सुप्रीतो राघव प्रेतात्मवान्। आदित्यं पृच्छ जप्तवेदं परमहर्षमवाप्तवान्। तिराचम्य शुचिभूर्तवा धनुर्दाय वीर्यवान्। रावणं पृच्छ हस्तात्मा जयार्थ सपुपागतम्। सर्वयत्नेन महता वृत्तस्तस्य वधे अभवत्। अथ रविरवदनी निरीक्ष्य रामं मुदित्मना परमं प्रहसमाण। निशिचरपति सञ्चयमा विदित्वा सुरगणमध्ये गातो वच सत्वरेति। इति श्री वाल्मीकि रामायणे युद्धकाण्डे अगस्त्य प्रोक्तम् आदित्य हृदय स्तोत्रं सम्पूर्ण।